मीट द गिम्प इत्यत्र भवद्भ्यः स्वागतम्। राल्फ स्टेनर्ट महाभागः इदं नॉर्दर्न जर्मनी इति देशस्थे ब्रेमन इति स्थाने ध्वन्यंकनं कृतवान्। अद्यतन पाठार्थम् अहं भवते प्रश्नोत्तर सञ्चिकायाः वाग्दानम् अकरवम्। वयं काभिश्चित् वार्ताभिः आरभामहे। अहम् एतावता एव भवते gimpusers.com इति विषये उक्तवान्। तेषां सविधे गिम्प इत्यस्य वीडियो पॉडकास्ट इति विषयिणी महद्वार्तास्ति, किन्तु भवते एतावतैव तत् पॉडकास्ट इति विषयके ज्ञानमस्ति। अतः वयम् अवारोहण पृष्ठं प्रति गच्छामः। अत्र भवान् गिम्प 2.4.0 रिलीज कैंडिडेट इति इदं पश्यति। तत् विंडोज इत्येतदर्थम् अपि च मच्चिन्तानुसारं एप्पल मैकेंटोश इत्यस्य कृते लभ्यमस्ति। मम संविधाः विहाय बहुभ्यः लिनक्स इति संविधाभ्यः इदं इनसोर्स इत्यस्ति। यतो हि उबंटु इत्यस्य अपेक्षितैः कैश्चित् लाइब्रेरीज इत्येतैः सह निर्वहणं दुष्करम्, अतः गिम्प 2.4.0 इतीदं आगमिष्यति। भवान् gimpusers.com इत्यस्य उपरि विद्यमान जवनिकायाः उपरि अत्र एतत् स्थानं पश्यतु। इदं गिम्प इति विषयकाणां बहुसूच्यांशानां प्रदातृद्वयं मेलिंग लिस्ट्स इत्यस्य प्रतिफलनं करोति। प्रथमं गिम्प यूजर मेलिंग लिस्ट इत्यस्ति, तदहं भवते पठितुं सूचयामि। गिम्प डेवलपर लिस्ट इत्यस्य अर्थावगाहनार्थं मह्यम अतीव कष्टमस्ति, प्रायः भवतः कृतेपि। अत्र प्रश्नस्य उत्तरं दातुमेका चर्चा अस्ति, तद्विषये मह्यं ज्ञानं नासीत्। वयमत्र तत् पश्यामः। अत्रत्यः प्रथमप्रश्नः अलेक्स बर्स इत्येतेन पृष्टः अस्ति। सैम्पल पॉइंट टैब इत्यनेन किं कृतमिति सः पृष्टवान्, अपि च प्रश्नोऽयं मया नावगतः, किन्तु मह्यं अलेक्स इत्येषः पूर्वपरिचितः, यतोहि भवद्भ्यः सञ्चिकाः प्रापयितुम् अपि च मह्यं गूगल साइट इतीदं व्यवस्थापयितुं सः साहाय्यम् अकरोत्। अत्र टिम जेडलिका इत्येषः उत्तरितवान्, टिम इत्येनमहं जानामि, यतोहि तस्य सविधे अन्तर्जाले बृहत् वितरकम् अपि च अन्तर्जालस्य सकाशात् महती नलिका अस्ति। मया अत्र उपयुज्यमानाः सञ्चिकाः भवन्तः यथा अवारोपयितुं शक्नुयुः तथा व्यवस्थाप्रक्रियायां वयं स्मः। अहं भवते तद्विषये कथयन् भवामि। meetthegimp.org इत्यस्य विभागे पश्यतु, तथैव तत्र भवते डौन्लोड आइकॉन इति इदं प्राप्यते इति एवमेव पश्यतु। अत्र टिम इत्येषः अलेक्स इत्यस्य प्रश्नस्य कृते उत्तरितवान्। अत्रत्य एतत् प्रश्नोत्तरयोः संवादार्थं भवतोः कृते अहं धन्यवादान् अर्पये। सैम्पल पॉइंट्स इति मे कंट्रोल इति कीलकस्य ग्रहणेन विना निर्मातुं शक्याः। सारकं मेजरमेंट बार इत्यत्र संस्थाप्य कंट्रोल इति कीलकं गृहीत्वा भवते सैम्पल इतीदं यत्र करणीयं तत्र पॉइंट इतीदं कर्षयित्वा भवान् सैम्पल पॉइंट्स इतीदं निर्मातुं शक्यते इति टिम महाभागः लिखति। अत्र इतोपि अग्रे प्रश्नाः सन्ति, किन्तु अहं तान् अनन्तरं पश्यामि। अहं तद्विषये न कदापि श्रुतवान्, मया तत् प्रश्नः करणीयः। तत्कर्तुमहं गिम्प इतीदमारभ्य मै शिप् इन् द फाग् इति परिचितं चित्रं तस्मिन् आरोपयामि। इदानीमहं वामभागस्य रूलर इत्यत्र गत्वा कंट्रोल इति कीलकं नुत्त्वा रूलर इतीदं बहिः कर्षयामि। मौस् कर्सर् इतीदं ऐड्रापर् प्रति परिवर्तयति, तथैव एकरेखापेक्षया मया रेखाद्वयं प्राप्यते इति अत्र भवन्तः पश्यन्ति। मौस् बटन् अपि च कंट्रोल इति कीलकं त्यजतु, भवद्भिः संख्या एक इति पॉइंट इतीदं लभ्यते, अपि चाहं मौस् बटन् इतीदं गृहीत्वा कंट्रोल इति कीलकस्य नोदनेन विना रूलर इतीदं बहिः कर्षयामि चेत् मया अत्र एकैव रेखा लभ्यते, तस्योपरि वस्तूनि व्यवस्थापयितुम् इदम् उपयुज्यते। उपरितन रूलर इत्यनेन वयमिदमेव कार्यविधानं कर्तुं प्रयतामहे।
अहं कंट्रोल इति कीलकं अपि च माउस बटन इति इदं नुत्वा रूलर इति इदमधः कर्षयित्वा अत्र त्यजामि। एवं अत्र मया संख्याद्वयं प्राप्तमस्ति। संख्या एका एतावतैव अत्र अस्ति, किन्तु मया न कापि संवादपेटिका दृश्यते। अतः साधनविकल्पानाम् उपरि नुत्वा साधनपेटिकायाः कलर पिकर इतीदं चिनोमि, किन्तुत्र मया न किमपि दृश्यते। किन्तु फाइल्स इत्यत्र डायलॉग इति विषयक प्रस्तावः स्मरणे अस्ति, अतः अहं फाइल इतीदं नुत्वा डायलॉग्स प्रति गच्छामि। अत्र सैंपल पॉइंट्स इति डायलॉग इत्येकमस्ति। यदा भवान् तस्य उपरि नुदति तदा भवता अत्र 1 अपि च 2 इत्येताभ्यां सैंपल पॉइंट्स इति मे प्राप्ताः। इदं चित्रस्थ विविध बिन्दूनां वर्णसूच्यांशस्य प्राप्तिविधानम् एकमस्ति। वर्णस्य सूच्यांशं प्राप्तुमिदानीं मया एकम् उत्तमविधानम् अवगतम्। अत्राहं चित्रकणम् आर्जीबी इत्येतत् प्रति परिवर्तयितुं शक्नोमि। मया रक्तं हरितं नीलमित्येतेभ्यः मूल्यानि प्राप्यन्ते, अपि च आल्फा इतीदं पर्सेंटेज इति रूपेण प्रदर्श्यते। अत्र चित्रकणेषु भवान् वर्णानां यथार्थसङ्ख्यायाः मूल्यानि पश्यति। यदा आर्जीबी इतीदं चीयते तदा भवान् एचटीएमएल इत्येतदर्थं हेक्स कोड इतीदं पश्यति। आर्जीबी इत्येतदहं एचएसवी अथवा सीएमवाईके इति वर्णप्रतिरूपं प्रति परिवर्तयितुं शक्नोमि, तदहं अनन्तरं विवृणोमि। अग्रिमः प्रश्नोऽपि वर्णः अपि च कलर पिकर इत्यस्य सम्बद्धः अस्ति। भवान् कलर पिकर इतीदं स्वीकृत्य चित्रस्य वर्णसूच्यांशान् प्राप्तुं शक्नोति इति अहं शिप् इन् द फाग् इति पोड्कास्ट् इत्यस्मिन् सूचितवान्। एकस्य स्तरस्य वर्णः न फलितवर्णस्य सूच्यांशः कथं प्राप्तव्यः इति ग्लूलियो इत्येषः अत्र पृच्छति। तस्य एकं प्रकारम् इदानीमेव भवान् दृष्टवान्, किन्तुत्र अन्यत् विधानमपि अस्ति। मम कलर पिकर इतीदं चितमस्ति, अहं शिफ्ट् इतीदं गृहीत्वा चित्रे नुदामि चेत् मया इदानीन्तनचित्रस्य सूच्यांशः लभ्यते। अत्र नौका, सस्यानि अपि च आकाशः श्वेते अस्ति इति भवान् पश्यति। अयं न तावत् तृप्तिकरपरिणामः अस्ति। अस्य कारणं श्वेतपृष्ठदेशस्य चयनम्। अतः अहं लेयर्स इति संवादपेटिकां गत्वा तत्र तस्य पूर्वतन बैकग्राउंड इति स्तरं प्रति परिवर्तयामि। भवान् पटले यत् पश्यति तदपेक्षया अयं पूर्णतया भिन्नः वर्णः इति पश्यति। लेयर्स इति संवादपेटिकायां सैंपल मर्ज्ड इत्येकः विकल्पः अस्ति। भवान् तत् सक्रियं करोति चेत् भवते सर्वेषां स्टैक्ड लेयर्स इत्येतेषां फलितं लभ्यते। सैंपल मर्ज्ड इत्येतेन सह कलर पिकर इन्फॉर्मेशन इत्यत्र फोरग्राउंड कलर इतीदं सर्वदा परिवर्त्यमानं भवान् पश्यति। सक्रियभूते सैंपल मर्ज्ड इत्यत्र भवते सर्वस्तराणां परिणामः प्राप्यते। भवान् सैंपल मर्ज्ड इति विकल्पं निष्क्रियं करोति चेत् एक्टिव लेयर इत्यस्मात् भवता केवलं वर्णसूच्यांशः लभ्यते। पूर्वतनपाठे इदं वक्तुं विस्मृतवान्। भवान् ब्लू लेयर इति इदं चिनोति चेत् भवता नीलवर्णस्य सूच्यांशः लभ्यते। अतः पुनः प्रतिगत्वा सैंपल मर्ज्ड इति इदं चित्वानन्तरं भवता सर्वस्तराणां परिणामाः प्राप्यन्ते। अत्र सैंपल एवरेज इति अन्य विकल्पोऽपि अस्ति। भवान् इदं चिनोति चेत् भवता बृहत् कलर पिकर इतीदम् अपि च तत्प्रदेशस्थानां सर्वेषां चित्रकणानां एवरेज इतीदं प्राप्यते। प्रत्येकं चित्रकणयोः मध्ये विद्यमानं बृहद्भेदं नॉइसी इमेज इत्येतदर्थं वर्णसूच्यांशं प्राप्तुमयम् उत्तमविकल्पः अस्ति। ग्लूलियो इत्यस्य सविधे गिम्प इत्येतदर्थम् अन्यसूचना अस्ति। भवान् सञ्चिकायाः नाम्नः कृते .xcf इति केवलम् अनुपयुज्य xcf.pz2 अथवा xcf.bz2 इतीदम् उपयुज्यते चेत् गिम्प इतीदं चित्रं
संकोचं करोति अपि च भवता इतोपि लघ्वाकारस्य सञ्चिका प्राप्यते इदं विंडोज मशीन इत्यत्रापि कार्यं करोतीति अहं न जानामि भवता तस्य यत्नः विधेयः भवान् सञ्चिकां xcf.zip इति नामकरणं करोति चेत् कदाचित् विंडोज इत्यत्र तत् कार्यं कुर्यात् किन्तुदं सत्यमस्ति इति नाहं जाने प्रायः यः कोऽपि अस्य प्रयत्नं विधाय ब्लॉग इत्यत्र पोस्ट कुर्यात् डिमिट्री इत्यस्मात् अन्यः प्रश्नः आगच्छति भिन्नं कोडेक् इत्यस्य प्रयत्नेन दृश्यलेखस्य गुणवत्ततायाः अधिकं कर्तुं साध्यमस्ति किम् इति सः पृच्छति किन्तु मया लिनक्स इत्येतदर्थं कोडेक् H264 इत्यस्य उचितं संस्करणं न प्राप्तम् अत्र वाणिज्यसंस्करणमस्ति किन्तु मह्यं तत् बहुमूल्ययुतम् अस्ति एवमेव इयमेका अभिरुचिः अस्ति उपारोपणं कर्तुमहं धनं ददामि तद् बहु नास्ति किन्तु मह्यम् अस्योपरि धनं व्ययीकर्तुम् इच्छा नास्ति किन्तु भवद्भ्यः एकः विशेषप्रश्नः अस्ति सर्वेऽपि कुर्वन्तीति अहमपि इदम् 800x600 चित्रकणेषु अङ्कनं कृत्वा 640x480 चित्रकणेभ्यः न्यूनीकरोमि एवं रीत्या तद् एप्पल टीवी इत्यादीनाम् उपरि कार्यं करोति मम प्रश्नः नाम भवान् मूलसञ्चिकायाः आकारम् 800x600 इतीदम् अधिकं पुरस्करोति किम् चित्रम् अतिस्पष्टम् अपि च भवता द्रष्टव्यम् आसीत् सञ्चिकाः किञ्चित् बृहत्यः भवन्ति केभ्यश्चित् एतावत् बृहत्सञ्चिकाः द्रष्टुं यथार्थतया साध्यं नास्ति एट् हण्ड्रेड् बै सिक्स् हण्ड्रेड् इत्यस्मिन् अहमेकं टेस्ट् फैल् इतीदं कृत्वा तत् उपारोपयामि प्रायः भवान् तस्य यत्नं कृत्वा मह्यं किञ्चित् अभिप्रायं दातुमर्हति अत्र अग्रिमटीकायाः विषये मह्यम् अतीव सन्तोषः अभवत् रोड्रिगो इत्येषः फोटोशाप् इत्यपेक्षया गिम्प् इतीदं तस्य चित्रकार्यार्थं क्रयस्य चिन्तने अस्ति इति वदति कर्व् इति साधनं विनाशरहिततया उपयोगविषये किमपि अस्ति किम् इत्येषः प्रश्नः एकः विटाली इत्यस्मात् मया ईपत्रद्वारा प्राप्तः अस्य प्रश्नस्य उत्तरं नो नाट् इन् गिम् इत्यस्ति फोटोशाप् इतीदम् एतत् एड्जस्ट्मेण्ट् लेयर् इत्येतेन सह तत्कर्तुं शक्यते अधिकाः गिम्प् प्रोग्रामर्स् इत्येते तस्योपरि कार्यं कुर्वन्तः सन्ति तथैव इम्प्लिमेण्ट् कर्तुं प्रयत्नं कुर्वन्तः सन्ति किन्तु एतावत्पर्यन्तं भवान् भवतः वर्णान् लेवल्स् इति साधनेन परिवर्तितवान् स्यात् तदनन्तरं कृतानि सर्वाणि सोपानानि अण्डु इतीदम् अकृत्वा एव भवान् भवतः कार्यम् अण्डु इति कर्तुं न शक्नोति अन्यः प्रश्नः ड्यूड्ली इत्यस्मात् सः टिप्स् फ्रोम् द टाप् फ्लोर् इत्यनेन अत्रत्यं मम पोड्कास्ट् इति प्रति आगतवान् अपि च गिम्प् 2.2.17 इतीदं स्वस्य गणकयन्त्रे प्रतिष्ठापनम् अकरोत् अहं तस्मै 2.3 अथवा 2.4 रिलीस्ड् केण्डिडेट् इतीदं सूचयामि यतोहि तानि 2.2 सीरीस् इत्यपेक्षया बहूत्तमानि सन्ति सः अक्कन् पीक् इत्यनेन लिखितं बिगिनिङ्ग् गिम्प् फ्रोम् नोवैस् टु प्रोफेशनल् इति पुस्तकस्य विषये पृच्छन्नस्ति मत्सविधे इदं पुस्तकमस्ति भवान् गिम्प् इतीदम् आरब्धुमिच्छति चेत् इदं यथार्थतया उत्तममस्ति अथवा भवते किञ्चित् ज्ञानमस्ति चेत् तदापि इदमतीव उत्तमपुस्तकमस्ति इदमेकं प्रायोगिकपुस्तकम् अस्ति अपि चाहं यथार्थतया तत् पुस्तकं सूचयितुं शक्नोमि भवान् क्रेतुमिच्छति चेत् अपि च भवान् युनैटेड् स्टेट्स् इति देशे वसति चेत् अहं ब्लाक् इत्यस्य शृङ्खलमेकं स्थापयामि अस्मिन् आफर् इति द्वारा भवान् पुस्तकमिदं क्रेतुं शक्नोति आपणिकः तस्मात् किञ्चित् धनं प्राप्नोति ग्रीष्मकालस्य विरामानन्तरं यदा मम कार्यम् आरब्धवान् ह्यः तदा मह्यमेकम् आघातः सञ्जातः सः महान् आघात एव स्यात् किन्तु अहं प्रथमवारं विंडोज इति गणकयन्त्रस्य इंटरनेट एक्सप्लोरर इत्यनेन सह मीट द गिम्प इतीदं ब्लॉक इत्यत्र दृष्टवान् मह्यं यथार्थतया आघातः सञ्जातः यतोहि सर्वाणि चित्राणि वर्धितानि अपि च
खण्डेषु न किमपि उचितत्वम् आसीत् अपि च एवम् अन्यदपि. अन्तिमतया अस्मिन् प्रदर्शने भवतः कृते सूचनारूपेण मत्सविधे शृङ्खलमेकम् अस्ति. फोटो पोड्कास्ट् इत्येतदर्थं फोटोकास्ट् नेट्वर्क् इत्ययमेकः महान् आकरः अस्ति. अहम् एतावतैव सदस्यः अस्मि, किन्तु जालदेशस्य उपरि नास्मि. जालदेशं पश्यतु, तत्र फोटोकास्ट् नेट्वर्क् इत्यस्य सदस्यैः निर्मितं पोड्कास्ट् इत्येकमस्ति. तत् फोकस् रिङ्ग् इति कथ्यते. अद्य अष्टमम् आख्यानम् बहिरागतम्. क्रमशः मीट् द गिम्प् इतीदं वामभागे दृग्गोचरं भवति. मह्यं भवतः सकाशात् साहाय्यमेकम् अपेक्ष्यते. मीट् द गिम्प् इति विषये प्रचारं करोतु, भवतः अभिप्रायं प्रेषयितुमिच्छति चेत् कृपया info@meetthegimp.org इत्यत्र प्रेषयतु. अधिकं विवरणं http://meetthegimp.org इत्यस्मिन् शृङ्खले लभ्यते. स्पोकन् ट्युटोरियल् परियोजनायाम् अनुवादकः IIT मुम्बईतः वासुदेवः, प्रवाचकः श्रीनवीनभट्टः उप्पिनपट्टणम्. धन्यवादाः.